पठ्यताम् द्वादशम। जी स्वामी जी। यः किलास सकिलास ईश्वरः ख्यात सत्त्वललितोर्ध्वमूर्धनि प्रत्यहं जननी यत्र तिष्ठति त्वं स सत्त्ववपुरद्रियस्य। उच्चस्य पूर्वतरम एक खंड खंड सत प्रसर गर्भया यया लक्षितम स्फुर विपूर्ण सत्तया यह अस्माभिः संपूर्णं न अधीतम्। पठ्यताम् खंड सत प्रसर गर्भया यया खंड सत्प्रसर गर्भयाया लक्षितम पुर विपूर्ण सत्तया लक्षितं स्फुरविपूर्णसत्तया तत्त्वमैश्वरमखण्डमम्बिकाम् तत्त्वमैश्वरमखण्डमम्बिकां त्वां प्रणौमखिल तत्त्वनायिकाम्। त्वां प्रणम्य अखिलतत्त्वनायिकाम्। एतावता भगवत्याः स्थूल सूक्ष्म कारण इत्यादीन् यत्र विश्वखेचरी मुखमरीचिजालकं तत्र भगवत्याः भाषा सर्वमिदं विभाति इति यावत् प्रतिपादितम्। इदानीं तत्त्वानां नायिका इति आगम सिद्धान्तं सूचयन् अखिल तत्त्वानाम् अथ अधुना सृज्यमान परस्पर विलक्षण भावगर्भया शक्तिया दर्शितं शिवतत्त्वं तादृश शक्ति संबंधात् सखंडम शक्ति तत्र शिवयोः अविनाभाव शक्ति संबंधात् सखंडम और शक्ति अविनाभावात् शक्ति संपर्कात् यावत् शिवयोः ईषत् पार्थक्यं भवति तावत् सखंडत्वम् और उभयोः ऐक ऐक सामरस्य विपेक्षया अखंडत्वम्। तो स्फुरद विपूर्ण सत्ता रूपेण न केवलेन अखंडम तु केवलेन अखंडम तदैव च शक्तितत्त्वमपि शक्तेः शिव अनतिरेकात् सा च शक्तिः सृष्टित्वेन भासकत्वेन च अखिलतत्त्वानां नायिका इति आगम सिद्धान्तं सूचयन् स्वाभीष्टां देवताम् अंबिकां प्रणमति। तत्र खंड सत प्रसर गर्भया यया लक्षितं स्फुर विपूर्ण सत्तया तत्त्वमैश्वरम् अखण्डमम्बिकां त्वां प्रणोम्यखिल तत्त्वनायिकाम्। स्वसंविदाकारतया स्वप्रकाशात्मना अवस्थितस्य तत्र प्रमेयत्वाभावात् संकोचाभावात् प्रमेयत्व संकोचाभावात् तत्र भवति सखण्डत्वम् न प्रमेयत्वा संकोचाभावात् भवति अखण्डत्वम्। तत्तु ऐश्वरम् अखण्डम् अंबिकायाः ऐश्वरम् अखण्डं तत्त्वं भवति सुरविपूर्ण सत्तया विपूर्ण स्फुरद लक्षितम् खण्ड सत्प्रसर गर्भया सत्प्रसरः शिशिक्षोन्मेषेण ईषद बहिर्मुखतया ये यदानीं वर्तते तदानीं सद्वितीयत्व अभ्यागमात्र चैत्य संपर्कः तदानीं जायते इदन्तायाः संयोगः भवति। शुद्धविद्यापर्यन्तं विदन्तायाः अतिरेकः यद्यपि न भवति तथापि तत्र सखण्डत्वम् अर्थात् अहन्ता इत्यनयोः किञ्चित् भवत्येव अन्योन्य प्रतियोगित्वभावः। तथैव खण्डसत्प्रसरः अखण्ड ऐश्वरम् अखण्डम् अंबिकाया उभयविधं तत्त्वनायिकायाः भगवत्याः उभयविधं रूपं प्रणोमि। तो देवताम् अंबिकां स्वाभीष्टं देवतां तत्र खण्डाः परस्परं भिन्नाः दिग्देशकाल वस्तु परिच्छिन्ना हि संतो भावाः। परस्परं भिन्नाः देशकाल वस्तु परिच्छिन्ना ये भावाः ते गर्भभूता यस्यां सा तथोक्ता तथा भूतया। तत्र देव्याः दिग्देशकाल वस्तु परिच्छिन्नानाम् अपि तत्र येषामपि एतानपि व्याप्नोति। तो देश काल देश परिच्छेदे सति अपि काल परिच्छेदे सति अपि वस्तु परिच्छेदे सति अपि
तत्र सखण्डत्वं देव्याः तत्र सखण्डत्वं नाम सा अवयवत्वं निरवयवत्वे सति अपि एषु सा अवयवत्व भावः तत्र किमपि भवति तेनापि तर्हि देवी अथर्वशीर्षे प्रोक्तम् अहं विद्या विद्यां चाहम् अहं ब्रह्मा ब्रह्मणि वेदितव्ये तत्र उभयोः विद्यात्मकत्वम् अविद्यात्मकत्वं सखण्डत्वम् अखण्डत्वं पूर्णत्वम् अपूर्णत्वम् एतेषाम् एव भावानां भगवती एव तत्र किं भवति समावेशः जायते अतएव भगवत्याः सखण्ड प्रसरगर्भया भगवत्या अखण्ड सखण्डत्वं खण्डत्वं सखण्डत्वम् अखण्डत्वं च उभयविधं रूपं स्तौति कालिदासः सन्तो भावाः ते गर्भभूता यस्यां सा तथोक्ता तथा भूतया यया शक्त्या उपाधिभूतया लक्षितं ज्ञापितम् ऐश्वरं तत्त्वं सखण्डम् उपाधिभूतया लक्षितं शक्तेः तत्र दिक्काल वस्तु परिच्छेद एव तत्र भाति तया उपाधयः ताभिः लक्षितं ज्ञापितम् ऐश्वर्यं तत्त्वं सखण्डम् ऐश्वरं तत्त्वं तद्रूपा सदरूपाम् अखिलतत्त्वानाम् उपादानत्वेन भासकत्वेन च नायिकान्तर्यामितया प्रेरयितिरी अंबिकाम् एतदाख्यां शक्तिं त्वां प्रणोमि इति वाक्ययोजना। तो अंतर्यामी अत्र तत्त्वनायिकां तत्त्वानां नायिका अत्र नायकानाम् अंतर्यामितया प्रेरकत्वं तत्र केवलं सत्ता स्फूर्ति इत्यादि आधानेन प्रेरकत्वं भवति अंतर्यामितया भगवती तत्र न प्रविष्टा गुणपिण्डस्यैव मधुरतां न मुञ्चति तथा गुणपिण्डस्यैव मधुरतां न मुञ्चति शिवतत्त्वम् आरभ्य पृथ्वीतत्त्वपर्यन्तं व्याप्तस्य शिवस्य यथा माधुर्यं यावत्तु सामान्यं तथैव शक्तिमत्ता विमर्शात्मकत्वं प्रकाशात्मकत्वं च यथावत् पृथ्वी तत्त्वपर्यन्तं यथावत् भवति। तो यतो हि परमेश्वर एव शक्तिशबलितः इच्छादिशक्तिशबलितः दृक्क्रिया शक्तिवान् परमेश्वर एव शिवादि पृथिव्यन्तं रूपं बिभर्ति तत्त्वात्मना अवतिष्ठति तर्ह्येव भगवत्याः तत्त्वानां नायिकम् अखिलतत्त्वनायिका यद्वा अखिलतत्त्वनायिकां तत्त्वानां 35 तत्त्वेषु अन्यतमा शिवसम्पर्क इत्यपि अखिलतत्त्वनायिकाम् इत्यस्य अर्थः एवं विधोऽपि सुसंगतम्। उपादानत्वेन भासकत्वेन नायिकाम् अंतर्यामितया प्रेरयितिरीम् अंबिकाम् एतदाख्यां शक्तिं वां माया कला विद्यारा कालनियति रूपाणि 11 शेषाणि तु सांख्यसम्मतानि आगमशास्त्रे तत्त्वनायिकाम् इति केषां तत्त्वानां नायिकाम् इति वीप्सायां शिवशक्ति सदा शिव ईश्वर शुद्ध विद्या माया कला विद्या राग काल नियत रूपाणि 11 तत्त्वानि तत्र आगम शास्त्रे विशिष्टा भवन्ति अन्यत्र तु लौकिकेषु सांख्याद्यागमेषु प्रसिद्धानि एव 24 तत्त्वानि 25 तत्त्वानि वा शक्तयस्तु यद्यपि चतस्रः तत्र ऐश्वरम् अखण्डम् अंबिकाम् तत्त्वम् अंबिकायाः ऐश्वरम् अखण्डं तत्त्वं शिवयोः अविनाभाव विपेक्षया सर्वाणि तत्त्वानि 35 चतुस्त्रिंशत् तत्त्वानि देव्याम् अंतर्भूतानि शक्ति तत्त्वे अंतर्भूतानि और शक्तिश्च स्वयं शिवेन अविनाभाव भाजा अतएव तत्र शक्ति नायिका यतो हि विमर्श प्राधान्येन एव चिद्गगनचन्द्रिकायाः तत्र विचारः क्रियते चिद्गगनचन्द्रिकायां भगवत्याः विमर्श पक्षस्य प्राधान्येन स्तवनं भवति अतएव देव्याः अखिलतत्त्वनायिकां भगवतीं प्रणौमि इति प्रणौमि नो इत्यस्यापि आवेश एव संविशामि नमः नमस्क्रिया अत्र पुरा एव अत्र अस्माभिः तत्र विवेचितं नमस्क्रियायाः तत्र उत्कृष्टत्वापकृष्टत्व तारतम्याभावात् नमस्क्रिया तत्र न संभवति
अदैव प्रणौमि अर्थात समाविशामि, मय्येव मन आधत्स्व मयि बुद्धिं निवेशय। निवेशनम एव तत्र प्रणामः भवति। उत्कृष्टत्वापकृष्टत्व और उच्चावचत्व तारतम्य सहिष्णुः नन्त्रिणम्य भावः अत्र न विपेक्षते। शक्तयस्तु यद्यपि चतस्रः प्रधानी भूता, ये अखिल शक्ति नायिकां प्रणौमि इत्यत्र एकवचन निर्देशः वर्तते। एकवचनेन अंबिका, रौद्री, ज्येष्ठा, वामा इति शक्तयः चतस्रः प्रधानी भूता। तथापि तासु अंबिका तत्वातीता। अंबिका तत्वातीता, तत्वानां नेत्री, केशास्तु त्रिस्रतत्वानुगताः। अंबिका शक्तिलक्षणम् आत्मनस्फुरणं पश्येद्या सा परमा कला अंबिका रूपमापन्ना पराग्वाक् समुदीरिता योगिनी हृदये नवचक्र निरूपण प्रकरणे। तत्र वामा, ज्येष्ठा, रौद्रा, अंबिका। यद्यपि अंबिका तत्र अष्टारे अंबिकायाः स्थानं प्रोक्तं, वामा, ज्येष्ठा, रौद्री एतासां त्रिकोणे अंबिका इत्यस्य अष्टारे स्थानं प्रोक्तं, तथापि तस्य पूर्ववर्तिः परायाः रूपत्वात् परा एव अंबिका रूपेण अभिव्यज्यते इति उक्त्या तत्र अंबिका रूपं मापन्ना परावाक् समुदीरिता। परावाक् एव अंबिका रूपम् आपद्यते अंबिका रूपेण। साम्प्रतं सत्वरजस्तमो गुणात्मकत्वेपि सत्वप्रधानम् ईश्वर शक्तिः कालीम् आदिभौतिकेश्वराधिष्ठित कैलास साम्येन आध्यात्मिक कैलास रूपतया वर्णयन् स्तौति। तत्र कैलासः द्विप्रकारः भवति। तत्र काली इति कल शब्द संख्यानयो कल शब्दने कल इत्यादि कल इति धातोः भुवादि गणेषु नानाविधान् रूपान् उद्दिश्य काली इति पदस्य बहुविधाः अर्थाः कल्पिताः। भौतिक ईश्वर अधिष्ठित कैलास साम्येन भौतिक ईश्वराधिष्ठित कैलास साम्येन अध्यात्मिक कैलास रूपतया वर्णयन् स्तौति। भौतिक कैलासः यत्र भवति तत्र मृगेन्द्र इत्यादि आगमेषु अन्यत्रापि दक्षिणामूर्ति संहितायां सर्वादौ कालाग्निरुद्रः भवति। कालाग्निरुद्रस्य पृष्ठे कूर्मः भवति। कूर्मः नाम ये कूर्मशक्तिः, तस्याभ्यन्तरे भवति, तस्य उपरि भवति भगवान् अनन्तः। अनन्तस्य फणासहस्र मध्ये कस्मिंश्चित् एकस्मिन्नेव फणे भवति वराह। वराहस्य तुण्डे पृथ्वी भवति, भूलोकः। भूलोके भवति कैलासः। भूलोकान्तरवर्ती भवति कैलास शिखरः। तस्य उपरि तस्य मध्ये भवति एकः स्फटिकमण्डपं। तत्र भवति मणिमय महासिंहासनं, कल्पवृक्षः। तस्य उपरि भगवान् परमेश्वरः, भगवान् शिवः विराजमानः। तद्भवति सर्वं भौतिकं कैलासं। यत्र यात्रादिविधौ जनाः गच्छन्ति, यह कैलास अत्र भौतिक ईश्वर अधिष्ठित कैलास साम्येन आध्यात्मिक कैलास रूपतया वर्णयति। तो तत्र कैलासः भौतिकः कैलासः भवति। यत्र कैलास पद यत्र प्रसिद्धि कैलासः के कैलास इत्यस्य के कैलासः के लसति, के जले लसति इति कैलासः। तत्र मानसरोवरे भगवतः तत्र कैलास शिखरस्य प्रतिबिम्बं निपतति। प्रतिबिम्बे के मानसरोवर जले लसति, प्रतिबिम्बतया शोभायमानं भवति यः स कैलासः। तो किल आसः इत्यपि अस्य कैलास इति यह किलास स किलास ईश्वरः। यह ईश्वरो जगत सर्गात् प्राक् एको अद्वितीयः एव आसीत् किल। ये अस्य नैरुक्तिकी व्युत्पत्तिः कैलास इत्यस्य यः किल आसा
किल इति किल निपातः भवति, किल आसः, यः सृष्टेः पूर्वम् आसीत् स किलासः कैलासः, यः किलास स किलास ईश्वरः, स ईश्वरः किलासः किलासपदवाच्यः, तथा च किलासस्य अयं निवासः कैलास इति लोके कैलासपद प्रसिद्धिः। किलासः सृष्टेः पूर्वं यः परमेश्वर आसीत् स किलासः और तस्य निवासस्थानं कैलासः, किलासस्य अयं निवासः कैलासः। ये तत्र महाभारते ऐङ्गः प्राचां देशे इत्यस्य आसीत्, तत्र देवदत्त नाम वनं ग्रामः, तत्रत्यः दैवदत्तिः। एवं यहापि किलासस्ययं निवासः कैलास इति लोके कैलासपद प्रसिद्धिः। यह किलास स किलास ईश्वरः ख्यात सत्व लुलितोर्ध्वमूर्धनि। हे जननी, यत्र यस्मिन् शक्तिरूपस्य कैलासस्य ख्यात सत्व लुलितोर्ध्वमूर्धनि ख्यातम शक्तिको तत्वे शास्त्र प्रसिद्धम यत् प्रधानीभूतं हिमस्थानमापन्नं शुभ्रं सत्वं तेन लुलितो विच्छुरितो व्याप्तो यः सत्वप्राधान्येन ऊर्ध्वम् उन्नतः मूर्धा शृंगम तस्मिन् प्रत्यहं नित्यं तिष्ठति स ईश्वराधिष्ठितः सत्ववपुः सत्वप्रधानस्त्वमेव अस्य ईश्वरस्य यः अद्रिः कैलासाख्यपर्वतः तद्रूपा इत्यर्थः। तत्र महाकविः कैलासपर्वतम् एव कैलासस्थाने यथा यत्र कैलास भगवत्या तत्र देव्याः प्रलयात् पूर्वं शिवेन अविनाभावभूतायाः सती एव यः किल आसा, तत्र पुरा यः सृष्टि प्रपंच सृष्टि शिक्षोन्मेषात् पूर्वं यः आसीत् स ईश्वरः तत्र भवति। स एव कैलासपर्वतेन यत्र निवसति तत्र किल भगवतः ईश्वरस्य परमेश्वरेण अधिष्ठितत्वात् एव स किलास इति नामधेयः। सृष्टेः पूर्ववर्ती परमेश्वरः तत्र कैलास, तस्य पर्वतस्य प्रसिद्धिः कैलास इति पदेन जाता। तो तत्र कैलास पदस्य प्रसिद्धिः यतो हि भगवत्यामेव भगवतः परमेश्वरस्य स्थितिर्वर्तते, अतएव अस्मिन् शक्तिरूपस्य कैलासस्य शक्तिरूपे प्रसिद्धिः वर्तते आगमशास्त्रे तत्त्वे शास्त्रप्रसिद्धं तत्प्रधानीभूतं हिमस्थापन्नां शुभ्रं सत्वं तेन लुलितो विच्छुरितो व्याप्तो यः सत्वप्राधान्येन ऊर्ध्वम् उन्नतः मूर्धा शृंगम यस्मिन् तस्मिन्नाह प्रत्यहं नित्यं तिष्ठति स ईश्वराधिष्ठितः सत्ववपुः सत्वप्रधानस्त्वमेव अस्य ईश्वरस्य यह अद्रिः कैलासाख्यपर्वतः तद्रूपा। तो ताम कैलास पर्वत रूपाम भगवती मत्र स्तौति, अर्थात भगवती कैलास पर्वत रूपा और तस्य यथा कश्चित् साधकः स्व उत्तमांगे कैलास इत्यस्य किलासः उत्तमांग शिरः इत्यप्यर्थः भवति। मतान्तरे तत्र कस्मिंश्चित् प्रसंगे प्रसिद्ध प्रयोग अवलोकन प्रसिद्ध प्रयोग दर्शनात् तो कैलासः भवति ये कैलासः ब्रह्मरन्ध्र तंत्रालोकरीत्या भक्त्या ये देव्याः तत्र विग्रहः भवति देवतायाः देव्याः वा तो शक्ति शरीरे गुरु शरीरे और स्वशिरसि वह्नौ मंडले यंत्रे तत्र भवन्ति कुलयोगाया कुलपूजायाः स्थानानि सन्ति। तत्र स्वमूर्धनि मूर्धस्थानम् आध्यात्मिक पक्षे और भौतिक पक्षे कैलास अद्रिः कैलास पर्वतः भगवत्या कैलास पर्वतः तद्रूपा एव कैलास पर्वते भगवती ही अधिष्ठानभूता यथा भगवत्याः शिरस् कैलास पर्वत रूपिण्या भगवत्याः उत्तमांगे उत्तमे स्थाने शिखरे भगवान् निवसति, अतएव कैलास पर्वतः भगवत्याः रूपम् और स्वयं तत्र स्थितः भगवान् परमेश्वरः। यो वस्य अद्रिः स सत्व वपुस्त्वमेव इति योजना। तत्र विशुद्ध सत्व प्रधानत्वात् तत्र हेम इत्यादीनां
शुभ्रात्मकत्वात् विशुद्ध सत्व प्रधानम कैलासः ईश्वर शक्ति त्रिगुणात्मकत्वे ईश्वराधिष्ठिते सत्व प्रधाने च इमानि वचनानि। तो सत्व प्रधानानि भवन्ति ज्ञानं वैराग्यम ऐश्वर्यं तपस्सत्यं क्षमा धृतिः सृष्टत्वमात्मसम्बद्धो यदिष्ठातृत्वमेव च अव्ययानि एतैतानि नित्यं तिष्ठन्ति शंकरे। तो यह ज्ञान वैराग्य ऐश्वर्यं तपः सत्यं क्षमा धृति तत् शंकरे नित्यं तिष्ठन्ति। सेवी एषा देवी एषा गुणमयी मम माया दुरत्या तत्र भगवत्याः एव जामेकां लोहितशुक्लकृष्णाम् और मय्यध्यक्षेण प्रकृति सुहिते सचराचरम् इत्यादिभिः तत्र त्रिगुणात्मिका प्रकृतिः सत्त्वशुद्ध्य विशुद्धा विशुद्धिभ्यां माया विद्ये च ते मते। तत्र मायाम् अविद्यां च व्यावृत्य विशुद्ध चिन्मयी शक्तिः विशुद्ध सत्व प्रधाना शक्तिः अवशिष्यते सा एव भवति कैलासः। तो तत्र यह किलास स किलास ईश्वरः तत्र निवसति भगवान परमेश्वरः। सांप्रतम अच्छा जी, तो अत्र लुलितम ऊर्ध्व सत्व ख्यात सत्व लुलितोर्ध्वमूर्धनि प्रत्यहम जननी यत्र तिष्ठति त्वं स सत्वरपुर अद्रिरस्य यः। तो कैलास शिखरः एव भगवत्याः रूपम् और तस्मिन् नित्य परमेश्वरः स्वप्रकाशात्मना स्वसंविदाकारतया परमेश्वरः नित्यं तिष्ठति। भगवती च सदा परमेश्वराकारे ध्यानस्थिमितलोचना इति कृत्वा भगवती सदैव तस्मिन्नेव अविनाभावभूता निवसति। तो सांप्रतम यत् सद ब्रह्मा अकल्पितमतीन्द्रियं बाह्य दृश्य प्रपंच संबंध शून्यत्वात् संगत्व श्रवणात् सत्वा सत्व रूप धर्म शून्यत्वेपि सदरूपत्वेन भावाभावयोर मध्यगतम सर्वोपाधिराहित्येन निराकारं च तद्रूपं कालीं प्रणत्य अनुकूलयति। आदौ विशुद्ध सत्व प्रधाना भगवती कैलास शिखराकारा परिणताः और परमेश्वरस्य आधारभूता अधिष्ठानभूता च वर्तते इति 12वें श्लोके निरूपितम्। अस्मिन् श्लोके भावाभावयोर्मध्यगतं सर्वोपाधिराहित्येन तत्र त्रिगुणानाम् उपाधिराहित्येन यद्वा सत्वादि संपर्कराहित्येन अर्थात त्रिगुणातीता भगवती अत्र काली इति पदेन अभिष्टूयते प्रणत्य अनुकूलयति तद्रूपां कालीं प्रणत्य अनुकूलयति। एतावता सुखसंगेन बदनाति ज्ञानसंगेन चानघ इति कृत्वा सत्वगुणस्य विशुद्धसत्त्वस्यपि किं न स्यात् तस्यापि गुणत्वात् बन्धनहेतुत्वात् भगवत्याः ईषद् अवरम् एव रूपं तावत् प्रतिपादितम्। इदानीं त्रिगुणातीतां भगवतीम् आद्यां निरूपयति। पठ्यतां जी। कल्पनातिगमतीन्द्रियं च यः कल्पनातिगमतीन्द्रियं च यत् लक्ष्यमुज्झति बहिर्मुखं तथा लक्ष्यमुज्झति बहिर्मुखं तथा अन्तरालगमभावभावयोः अन्तरालगमभावभावयोः तन्नतोऽस्मि सदहं निराकृतिः। तन्नतोऽस्मि सदहं निराकृतिः। सद्वस्तुः निराकृतिः निरवयवः तत्र जाति आकृति इत्यादि वर्ज्या सन्नतोऽस्मि अंतरालगम भाव भावयोः अभाव भावयोः अंतरवर्ती अर्थात भावातीता और अभावातीता। अभावस्य भी साक्षिणी भावस्य भी साक्षिणी। यदि भावस्यैव साक्षिणी तर्हि और अभावस्य साक्षिणी नास्ति तर्हि एव तस्य सम्यक् स्थितिर्न भविष्यति। भावाभावयोः अर्थात शिक्षोन्मेषस्य साक्षिणी प्रलयदशायाः साक्षिणी और सृष्टेः पूर्व शिक्षोन्मेषस्य पूर्ववर्तिनः वर्तित्वस्यापि साक्षिणी। भाव भाव अभाव भावयोः अंतरालगम अंतराल स्थिता यद्वा भावमपि व्याप्नोति और अभावमपि व्याप्नोति। तत्र प्रोक्तं शून्यं च
अशून्यम चाहम, शून्य रूपापि अहमेव, अशून्य रूपापि अहमेव। तो एवं कल्पनातिगम अतीन्द्रियम च, कल्पनादिकम अंतःकरणादि, अंतःकरण अनवच्छिन्नम कल्पनातिगम, अतीन्द्रियम विषयेन्द्रिय सन्निकर्षादिभ्यः अग्राह्यम, सन्निकर्षादिवत् सन्निकर्षादि विषयत्वाभावात्। यह यद लक्ष्यम मुह्यति बहिर्मुखम तथा यद लक्ष्यम मुह्यति लक्ष्यम परित्यजति बाह्य दृश्य प्रपंच शून्य संबंधत्वम। लक्ष्य लक्ष्य मुह्यति लक्ष्यम परित्यजति, लक्ष्यम परित्यज्य अलक्ष्य रूपेण अवतिष्ठति, तद्भवति भगवत्याः पारमार्थिकं रूपम्। कल्पनातिगमतीन्द्रियं परमशिवस्य शक्तिकार्यत्वाभावेन कल्पनातिगत्वम्। गंधवत्वा भावेन, तत्र चित्रशक्तिः शब्दस्पर्श रूपरस गंधवत्वा भावेन तद्रूपा भावेन सुख दुखादि रूपत्वा भावेन च इंद्रिया गोचरत्वम्। अर्थात प्रमेय कूटौ अवतीर्णं भवति शक्ति तत्व। बाह्य दृश्य संबंध शून्यम च असंगो न हि सज्जते। तत्र बाह्य संबंध प्रपंच संबंध शून्यत्वम, बाह्य दृश्य प्रपंचम अर्थात अंतःकरण असंभिन्न, अंतःकरण संभिन्न बोधः इंद्रियादिभ्यः, तत्र इंद्रियादिभ्यः ये अनुव्यवसायात्मकाया प्रीति, अनुव्यवसायात्मिकाया प्रीतिर्भवति, तस्यापि अविषयत्वात् संगो न हि सज्जते। स एष आदेशो नेति नेति इति निषेधमुखेन, प्रपंच निषेधमुखेन भगवती श्रुति अपि भगवत्याः एवमेव निरूपणं करोति। भावाभावयोः। अच्छा, ये स्पष्टम क्यों जी बॉबी जी? जी स्वामी जी। कल्पनातिगम किम अतीन्द्रियम किम, लक्ष्यम मुह्य बहिर्मुखतया यह लक्ष्यम विहाय यह बहिर्मुखतया शिशिक्षोन्मेष संपृक्ता या भगवती भवति, शिशिक्षोन्मेषवती भगवती या भवती, सा गम अगम भाव और अभावयोः, भावा भाव विलक्षणा, यत्तत्वं भावादतीतम अभावादतीतम अभावाच्च अतीतम तदेव तत्वं भावाभावयोर्विलक्षणं भवितुमर्हति। केवलं भावात्मकं तत्वं और अभावात्मकं तत्वं नहीं, किंतु एभ्यः उभयोरतीतं तत्वं अंतरालगतं तन्नतोस्मि। यह अंतरालगतं नाम भावयोरन्तर्वर्ती, तद अर्थः सम्यक् न भवति। उभाभ्याम अतीतं तत्वं तन्नतोस्मि सदहं निराकृतिः। तं सद्भूतं भगवती निराकृतिं निरवयवाम् अहं नतोस्मि। यावत् त्रिगुणात्मकत्वं तावत् तत्र भवति नन्तृणम्य भावः, तावत् भवति भगवत्याः तत्र गुणाद्यवच्छेदत्वम्। आगम तु तत्त्वानि एव भवन्ति। मन बुद्धि अहंकार एव सत्वगुण रज तम इत्येतेषां कार्याणि भवन्ति। स्वयं भगवती प्रकृति तत्वम् आरभ्य और शिव तत्व पर्यन्तं भगवती एव उत्तरोत्तरं तत्र तत्वातीता भवति। शक्ति तत्व पर्यन्तं, शक्ति तत्वं स्वतः त्रिगुणातीतम्। उपाधिकृत परिच्छेदराहित्ये प्रमाणं च सत्यं ज्ञानमनन्तं ब्रह्म इति श्रुतौ अनंतपद सर्व परिच्छेदराहित्यं तद्देश परिच्छेद काल परिच्छेद वस्तु परिच्छेद राहित्यार्थकत्वेन ध्येयम्। सन्नतोस्मि सदहं निराकृत नम इति इत्यपि समावेशे एव भवति। सद्वस्तुः सद यत् सत्तत्वं तत्र भवति त्रैकालिकबाध्यत्वाभावः, तत्र असद्वस्तुः प्रति सद नाम अत्र सदसद विलक्षणं भवति। असद प्रतियोगी सद अत्र न भवति। सद नाम सद्रूपम, यथा चिद्रूपम सद्रूपम आनंदरूपम तत्सर्वं तत्प्रतियोगिनां व्यावर्धनाय तत् अस्मिन् न भवति इति कृत्वा असद व्यावर्तनाय सत्प्रोक्तं। ताम तम नतोस्मि, तत्र सद्वितीयत्वाभावात् नन्तरनम्य भावाभावात् तत् निराकृतेरपि निराकृतिः अपि निरवयवस्य
कर्पादादिरहितस्य तत्र उत्कृष्टत्वापकृष्टत्व न तृणम्य भावः तत्रापि न सिद्ध्यति। अतैव न तोऽस्मि इत्यस्य ध्येया अत्र ध्येयम् इति लिखितं, किन्तु वस्तुतस्तु स्वात्मा भेदेन अभ्युपगच्छामि समाविशामि वा। शोभनम्। जी स्वामीचरण। अथ सदैव सौम्य इदमग्रे आसीत् एकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजा ये य तदिदं सर्वमसृजत यदिदं किंच तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इत्यादि श्रुतिसिद्धं ब्रह्मणः तत्कार्यात्मना भवनि स्वातन्त्र्यं सर्गादौ अद्वयत्वं सत्यत्वं च तद्विष्णोः परमं पदं सदा परिपश्यन्ति सूरयः इति श्रुतिप्रसिद्धं शक्तिमतोरभेदेन अभेदेन शक्तिपद रूपम च वर्णयन् ध्यानेन तत्सेवां प्रतिजानीते। तो एवं विधः यत् सदैव सौम्य इत्यादिभिः श्रुतिभिः आगमैश्च प्रतिपादितं यत् तत्त्वं शक्तिपद रूपं तन् वर्णयन् ध्यानेन तत्सेवां प्रतिजानीते। अम्ब यद् भवति तत्तदात्मना यद्भवति तत्तदात्मना स्वैरिताम् अजहृदद्वयोदयम् स्वैरिताम् अजहद्वयोदयम् तावकं पदमपाकृतक्रमम् ब्रह्म तत्सदिति वा श्रुतं भजे। ब्रह्म तत्सदिति वा श्रुतं भजे। वा वैकल्पिकेन अस्य पूर्ववर्तीषु श्लोकेषु भगवत्याः आगमशास्त्रसम्मतं तत्र मरीचिजाल इत्यादिभिः आगमोक्तं रूपं प्रतिपादितम्। इदानीम् अस्मिन्नपि साम्बपञ्चाशिकादिवत् सागम ब्रह्मचर्चा वर्तते। औपनिषद सिद्धांतं शौध सिद्धांतम् अपि प्रतिपादितम् और तस्य उपोदबलकत्वेन आगमशास्त्र सम्मतं सिद्धान्तम् अपि अत्र उपन्यस्तं महाकविना। अम्ब तद्भवति तत्तदात्मना हे अम्ब हे माता तत्तदात्मना स्वैरितां यत् तत्तदात्मना अजहद द्वयोदयम्। ये द्विप्रकाराया अजहत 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 अद्वयोदयम्। अजहत अद्वयोदयम् स्वैरिता स्वातन्त्र्यशक्तिः भगवत्याः परमेश्वर अविनाभावभूता स्वातन्त्र्यशक्तिरेव तावत् प्रधानभूता। हे अम्ब यत् तत्तदात्मना तत्तादात्म्येन स्वैरिता स्वातन्त्र्यशक्तेः विलासः यद्भवति उच्छलनं यद्भवति तो स्वातन्त्र्यशक्तिरेव ज्ञानेच्छा क्रियाचित् परा इत्यादिकारेण प्रसरति। किन्तु ज्ञानेच्छा ज्ञान क्रियाचित् परा इत्यादि कारणाम् आपन्ना सा भिन्ना तस्यां भेदः न उत्पद्यते सा यथावत् एका एव अवशिष्यते इति तत्र मृगेन्द्रागमे और शैव परिभाषा इत्यादिषु महता विस्तरेण प्रतिपादितम्। स्वैरिताम् अजहदद्वयोदयम् तावकं पदमपाकृतक्रमम् ब्रह्म तत्सदिति वा श्रुतं भजे। तो अद्वयेन जहत अजहत अत्यजत स्वातंत्र शक्तिं विहाय अत्र त्यागः तत्र नास्ति। त्यागः तत्र पार्थक्ये अर्थे अपादानादि अर्थे त्यागः नास्ति, किन्तु स्वस्मिन् प्रविलाप्य तस्य स्वातंत्र शक्ति भावं परित्यज्य एवं अस्य अर्थः ऊह्यते। अद्वयोदयम् अद्वयं द्वयाभाव उदये सर्गादौ च तथाभूतं तत्तदात्मना चराचर जगद रूपेण भवति। तद अपाकृत क्रमम् अपाकृतो निरस्तक्रमः पौर्वापर्य रूपः सर्गादिक्रमो वा यत्र तथा भूतं तावकं पदं धाम श्रुतं वा भजे इति भजे इत्यस्य सर्वत्र अन्वयः। सदिति श्रुतं तत्सत्यम् इति तत्सत्यम् इति श्रुत्वा सत्येन प्रसिद्धं ब्रह्म वा ब्रह्म एव। अत्र सत्यत्वेन प्रसिद्धं ब्रह्म वा ब्रह्म एव। अत्र वा शब्दः एवकारः अन्य व्यावर्तनार्थं वा वैकल्पे अर्थे न भवति। वा एवकारार्थः सावग्रह अर्थ अवधारणार्थं वा शब्दः। तथा च कोशः वा स्याद् विकल्पो पमयोरेव अर्थेपि
समुच्चयेपि अहं भजे ध्यान योगेन समाविशामि। अत्र वा इति नवेति विभाषा वैयाकरणानां विभाषा अत्र नास्ति। नवेति विभाषा वा जो है वा पदम अत्र एवकारार्थे तत्र कोशे भी लिखितं वा शब्दः समुच्चयेपि यद्वा विकल्पोपमयोः एव अर्थेपि वा शब्दः प्रयुज्यते ताम स्वैरिताम अजमहद स्वैरिताम अजहद अजहद अद्वयोदयम। स्वैरिता स्वातंत्र्य शक्तेः उच्छ तत्र स्वातंत्र्य शक्तेः ज्ञान क्रिया चित्परा इत्यादि रूपेण परिणामं विहाय यदानीं सा सर्वासाम् इतरासां पंचशक्तीनां स्वातंत्र्य शक्त्याम् अर्थात स्वैरितां इच्छा स्वातंत्र्य शक्त्याम् अंतर्भावः भवति। स्वातंत्र्य शक्ति च परमेश्वरेण अविनाभाव भूता यदानीं तिष्ठति तदानीं तस्याम् अवस्थायाम् अद्वयस्य उदयः अद्वयोद्वयम्। तो तत् कीदृशम् अद्वयोदयं तावकं पदमपाकृतक्रमम्। तत्र पौर्वापर्यादिक्रमः सृष्टिस्थितिलय तिरोधाननाख्य भाषा इत्यादि क्रमः तत्र अस्य क्रमस्य तत्र प्रसंगः न भवति। अपाकृतक्रमं तत्र क्रमः अक्रमः यद्वा क्रमाक्रमः तत्र अप्रासंगिकं तस्मिन् ब्रह्मपदे अद्वयपदे। तो तम ब्रह्म तत्सदिति वा श्रुतं भजे। श्रुतं श्रुति प्रतिपादितं तत्सद ब्रह्म इति भगवत्याः यत्पदं तमहं भजे ध्यान योगेन समाविशामि यद्वा स्वात्मा भेदेन परामृशा। शोभनम् जी स्वामीचरण। स्पष्टं भवति न वा? जी स्पष्टं भवति स्वामीचरण। शास्त्रीकक्षायाः छात्राणां पाठ्यक्रमे वर्तते। शास्त्री तो भवता सुकरतया अधिगन्तुं शक्यते। अथाधुना शिवस्य देशकालाभ्याम् अपरिच्छिन्नस्य तत्तदात्मना बहूनि रूपाणि आश्रयता च देशकालाभ्यां विशेषतो दिनपक्षमासादि भेदेन काशी प्रयागादि देश भेदेन च कलना शास्त्रविहिता शास्त्रेषु निगद्यते। तज्जाति व्यक्ति भेदेन भिन्ने जगति संशितक्रमं श्लोकानां जन्मस्थिति हेतुत्वेन हि इदं तव बहिर्मुख बहिर्विजृंभणं शिवस्वरूपात् बहिर्व्यापार इति आगमोक्त प्रकर्ष स्तुति मुखेन महाकालिकां स्तौति। तो अंतर्मुखतया सद्वितीय वर्जम शक्त्याः शिवा विना भावभूतं यद अद्वैत तत्वम्। तत्र लिखितं केनचित् ये गूढार्थदीपिकायां तस्यैकस्य शिवस्य मायिक गुणप्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षय क्षमतमां मूर्तित्रयीं तां नुमः। तत्र अद्वये परब्रह्मणि उमाश्लेषतः अत्र सृष्टि उन्मेष दशायां उमाश्लेषतः ब्रह्मणि यत्र ऐश्वर्यवती ईश्वरेत्यभिधया एकांतिक उपेता स्थितिः। तो ईश्वरवती ईश्वर इति अभिधया एकांतिकी अर्थात एकांतिकी नाम अन्यत्र तादृशं भवितुं न शक्यते न शक्नोति। अतएव एकांतिकी तत्र अप्रतिमा एकांतिकी स्थितिरूपेता और ततः भवति विश्वप्रसरः। तो चतुर्दशमे श्लोके अद्वय भावम् आसाद्य भगवत्याः अद्वयोदयं यत् अपाकृत क्रमं पदं तत्सद ब्रह्मयोम तत्सत इति निर्देश ब्रह्मण स्थितः प्रणवः और तत् सत् इत्यादिवत् त्रिविधं निर्देशं यस्य ब्रह्मणः भवति तदात्मिका ब्रह्मशक्ति ब्रह्मरूपिण्या भगवत्याः आद्यायाः स्तवनं विहितम्। इदानीं प्रसरदशायां देशकालकलना विशेषतो यद्भवानि विहितं निगद्यते। पठ्यताम्।
देश काल कलना विशेषतो देश काल कलना विशेषतो यद् भवानि विहितं निगद्यते यद् भवानि विहितं निगद्यते व्यक्ति जाति तनु संश्रित क्रमम् व्यक्तिजाति तनुसंश्रित क्रमम् अद्धितं तव बहिर्विजृंभणम् तद्धितं तव बहिर्विजृंभणम् अंतर्मुखतया अद्वय एकांततः अद्वैत दशायाम अद्वय दशायाम भगवत्याः यादृशी स्तुतिः संभवति तां विधाय इदानीं बहिर्विजृंभितायाः भगवत्याः तत् स्तमनं क्रियते तो देशकालकलना विशेषतः हे भवानी यत् भवानी विहितं निगद्यते देशावच्छिन्ना अत्र यद्यपि टीकाकारेण लिखितं देश इति स्थानेन दिश्यते अनेन इति दिशाः तत्र दिशा भवति पौर्वपर किं पूर्वपरावर दक्षिणोत्तर इत्यादि दिशासु दिशारूपेण या भगवती प्रसृता काल इत्यादि भगवता अधीतं तत्र भवदादिभिः त्रुटि निमेषात् अपि सूक्ष्मतरं कालम और प्रलय पर्यंतम त्रुटि मात्रा कालस्य सूक्ष्मतमं कालः किं भवति परमाणु हाँ जी कालस्य परमाणु त्रुटि लाक्षा इत्यादि वर्तते स्वामी। अच्छा त्रुटि त्रुटि लाक्षा त्रुटिः तो त्रुटिम् आरभ्य प्रलय पर्यन्तं कालं भगवती व्याप्नोति अर्थात तम तम कालेन स्वतः भगवत्यावच्छेदकत्वं न भवति अनन्तरूपत्वात् तो तावत् तन् कालं व्याप्नोति देशकालकलना विशेषतो यद्भवान् विशेषतः देशकाल वस्तु इत्यादि प्रामुख्येन देशतः अत्र देशतः नाम भगवत्याः ये तत्र किं वर्तते देश इति काशी प्रयाग इत्यादि स्थानेषु विशेष इति लिखितं किन्तु अत्र तत्रापि भगवतः यथा पुराणेषु श्रीमद्भागवतादौ वर्तते वेदादिर्वेदमाता च पौरुषं सूक्तमेव च द्वादशात्मा प्रयागश्च सर्वाणि एतानि हरेर्तनुः ये भगवतः परमेश्वरस्य शरीराणि सन्ति भगवत्या वा शरीराणि सन्ति तो तत्र विहितं देशे विहिता काले विहिता तत्र या कलना विहिता तत्र व्यक्ति जाति तनु संशितक्रमं व्यक्तिः क्वचित् व्यक्तिर्भवति क्वचित् जातिर्भवति क्वचित् व्यक्तिरेव भवति जातिर्न भवति क्वचित् व्यक्तिश्च भवति जातिश्च भवति क्वचित् व्यक्तिरेव भवति जातिरेव भवति व्यक्तिर्न भवति इमे किञ्चित् स्पष्टं करिष्यन्ति रामचन्द्र शर्मा महाभागा आचार्य चरण कमलेभ्यो नमो नमः। नैयायिकास्तु जात्याकृति व्यक्तयस्तु पदार्थः इत्यनेन अभिव्यक्ति प्राधान्येन एतेषां व्यवहारः भवति। कुत्र जाति प्राधान्येन व्यवहारः क्वचित् व्यक्ति प्राधान्येन व्यवहारः क्वचित् चेत् आकृति प्राधान्येन व्यवहारः इति नैयायिकानां मतमस्ति। व्यक्ति जाति और अत्र आकृति इति यतोहि देशकालकलना देशकालाद्यवच्छिन्नत्वम् एव कृतिः आकृति एवम् आचार्य व्यक्ति जाति तनुसंशितक्रमं तद्धितं तव तद्हि तव बहिर्विजृंभणम् अन्तःमुख विजृंभणं चतुर्दशमे श्लोके प्रतिपादितम् इदानीं बहिर्मुख विजृंभणं भगवत्याः आदौ देशतः कालतः वस्तुतः तदनन्तरं व्यक्ति जाति और कृति एषां रूपेण एतान् रूपान् आसाद्य भगवत्याः यद् बहिर्विजृंभणं भवति तद् भगवत्या एव विजृंभणं भवति इति अर्थात् बहिर्मुखप्रसरतया भगवत्याः यः सशिक्षोन्मेषविलासः तं च वयं प्रणमामः। हे भवानी शिवस्य सर्वदा अपरिच्छेद्यस्य चराचर रूपाकार परिग्रहेण विशेषतो देशकालाभ्यां कलनं यत् शास्त्र विहितं शिष्टैर्निगद्यते तद् व्यक्तिजाति तनुसंश्रितक्रमं व्यक्तिजाति तनुवोर् व्यक्तिजाति स्वरूपयोः संश्रितः
पौर्वापर्य रूपः क्रमो यस्य तत्तथा भूतं लोकानां जन्मस्थिति हेतुत्वेन हितं तव शिवस्वरूपात् बहिर्विजृम्भणं व्यापार विशेष इति योजना। अत्र 14मे श्लोके यद् भगवत्या रूपं प्रतिपादितं, 12मे अत्र 15मे वा यत् प्रतिपादितम्, उभयोः तद् किं गज कस्मिंश्चित् आलेख्य विशेषे गज वृषभयोः आकृतिवत् एकस्मिन्नेव वस्तुनि शिवशक्ति भेद विभाग कल्पनां कुर्मः इति किम् इति महार्थमञ्जरीकारः। बहिर्मुखतया अन्तर्मुखतया कश्चित् आलेख्यं भवति, आलेख्ये तत्र एकस्मात् पार्श्वात् अवलोकिते सति गजः प्रतीयते और अपरस्मात् वृषः प्रतीयते। तो तद्वत् बहिर्मुखतया शिशिक्षोन्मेष बहिर्विजृम्भण दिशा यदि आलोच्यते तर्हि भवति भगवत्याः रूपम्, और अंतर्मुखतया तत्र ब्रह्म तत्सत् इति अद्वैतभावम् आसाद्य क्रियते, तच्च भगवत्या एव रूपम्। तत्र एक भवो वा मोक्षो वा भवतु भवतीमेव भजताम्। अंतर्मुखतया किं बहिःप्रसरासु च एवं सकल निखिल मूर्ति सुमे भवदन्वया के मनसि जासु बहिःप्रसरासु च मनसि जासु अंतर्मुखतया अवस्थितायाः भगवत्या यद् रूपम् और बहिर्मुखतया यत् विजृम्भितं यद् विजृम्भणं बहिर्मुखतया तद् भगवत्या एव रूपम् इति एतावता साधितम्। कलना स्वरूपं च 12धा विभक्तं श्रीतन्त्रालोके चतुर्धानिके श्लोकचतुष्टयेन उक्तं। कलना इत्र शिवस्वरूपात् बहिर्विजृम्भणं व्यापार विशेषः इति योजना। अत्र जन्म स्थिति हेतुत्वेन हितं तव शिवस्वरूपत्वात् शिवस्वरूपात् बहिर्विजृम्भणं। कलना स्वरूपं च 12धा विभक्तम्। अत्र शिवस्वरूपात् बहिर्विजृम्भणम् इति एके। पाशुपतानां मते अत्र अध्येष्यामः शिवार्कमणिदीपिकायां यद्वा श्रीकण्ठभाष्ये पत्युरसामञ्जस्यात् इति सूत्रस्य व्याख्यानावसरे अस्मदाचार्यैः अस्य केवलं शक्तिरेव तद्विजृम्भणं भवति, शिवस्य न भवति। पुरुषः केवल दृष्टामात्रं भवति, शक्तिरेव प्रकृत्या एव तत्र विजृम्भणादिकं भवति। कूटस्थस्य कुतो विजृम्भणम् आचार्य? क्वचित् भवति शिवसम्पृक्तस्य एव शक्तिसम्पृक्तस्य शिवस्य एव विजृम्भणं भवति स्वातन्त्र्येण शक्या नै। प्रत्यभिज्ञा शास्त्रिणस्तु चितिस्वतन्त्रा विश्वसिद्धि हेतु स्वातन्त्र्येण केनापि अप्रेरितेन शिवादिसमाश्रयमन्तरेणैव शक्याः स्वातन्त्र्येण विश्वसिद्धि हेतुत्वं वर्तते। सत्यम् आचार्य, सत्यम्। कलनास्वरूपात् 12धा, किन्तु अत्र शिवस्वरूपात् बहिर्विजृम्भणं व्यापार विशेष इति योजना। जन्मस्थिति इत्येन तत्र लोकानां सृष्टेः प्रामुख्येन एवं प्रतिपादितं, न तु शिवयोः यद्वा शिवस्यैव केवलस्य शक्तेरेव केवलायाः और उभयोः सामर्थ्येन वा। अत्र पत्युरसामञ्जस्यात् अस्य सूत्रस्य व्याख्यानावसरे वयं अध्येष्यामः सर्वेषां मतं। कलनास्वरूपं च 12धा विभक्तं। क्षेपो ज्ञानं च संख्यानं गतिर्नाद इति क्रम। ये कलनास्वरूपं कल इति धातोः तत्तत् गण इत्यादिवपेक्षया भुवादि चुरादि तुदादि इत्यादिषु कल शब्दस्य कल धातोः बहवः अर्थाः प्रदीयन्ते। अन्यथा अपि धातूनामनेकार्थत्वात् इति सूत्रं वर्तते। क्षेपो कल धातुः क्षेपः, ज्ञानं, संख्यानं, गतिः, नादः। नादः अपि कल शब्दस्य अर्थः। ययोर्नान्तर्यातः तव लहरी लीला कलकलः। कलकलः अत्र नाद इति शब्देन। अस्य वर्तते गङ्गालहर्यां जगन्नाथ मिश्र महाभागस्य कवेः। तत्र ययोर्नाद अयं भिन्यकारः श्रवणयुगयोर् किं मनुष्याणाम् अयं हि न्यकारः श्रवण युगयोर्यत् मनुजानां ययोर्नान्तर्यातः तव लहरी लीला कलकलः। ये कलकल शब्द अत्र नाद इति
अर्थे प्रयुक्तम्। स्वात्मनो भेदनं क्षेपो, क्षेपः आत्मनः भेदनं, भेदितस्य विकल्पनं, ज्ञानं विकल्पः संख्यानम्, अन्यतो व्यतिभेदनात्। गतिः स्वरूपारोहित्वं प्रतिबिम्बवदेव तत् नादः स्वात्मपरामर्शम् येषां तद् विलोपनात् इति पंचविधामेतां कलनां कुर्वती परा देवी काली तथा काल कर्षिणी चेति कथ्यते। तो इमाश्च कलाः विजृंभापदेन उच्यते तदुक्तं तत्रैव इमाः प्रागुक्तकलनात् विजृंभा उच्यते यतः कलनात्। अत्र कलयति इत्यस्य भद्रं कलयति इति तत्र भद्रकाली इत्यस्य व्युत्पत्ति केनचित् एवं कृतं। भद्रं कल्याणं भदि कल्याणे इत्यस्मात् भदि कल्याणं कलयति इति काल। अत्र देवी तथा कालकर्षिणी चेति कथ्यते। कालकर्षिणी इति शैवागमिकानां तन्त्रालोकस्य मते अस्य ग्रन्थस्य उपजीव्य देवता कालकर्षिणी वर्तते। अग्रे कालकर्षिणी इति पदं काली अम्ब इत्यादि पदेभ्यः अपि अधिकं इव आवृत्तम्। इमाश्च कलना विजृंभापदेन उच्यते तदुक्तं तत्रैव इमा प्रादुक्तकलनात् विजृंभा उच्यते यतः विजृंभा च द्वादशेति भेदेति तत्र तन्त्रालोके चतुर्थानिके टीकायां जयरथेन समुद्धृतं क्वाचितकं वाक्यम्। तो कालकलना तत्र कलना स्वरूपं द्वादश प्रकारं तन्त्रालोकरीत्या प्रतिपादितम्। इदानीं विजृंभा पदं बहिर्विजृंभणं किं नाम विजृंभणं तत्र विजृंभा इति पदं इमा प्रागुक्तकलना तद्विजृंभो विजृंभा उच्यते यतः। विजृंभायाः द्वादश भेदाः तन्त्रालोके चतुर्थानिके टीकायां जयरथेन समुद्धृत्य क्वाचित्कं नाम यस्य मूलम् अनुसन्धातुं न शक्यते तद्भवति क्वाचित्कम्। तव च का न कला अखिलरम्बिके अस्य स्तोत्रस्य एकस्मिन्नेव ग्रन्थे माहेश्वराभिनवगुप्तेन गुप्तः लिखति उक्तं मयैव क्व उक्तम् इति न निर्दिष्टम्। अद्यावधि अस्य एकस्मिन् ग्रन्थे लिखितम् इति केनापि अनुसन्धातुं न शक्यतम्। एवम् आचार्य। ये गीता प्रेस इत्यस्मिन्नस्य यद्यपि लिखितम् अभिनवगुप्तीया कृति इत्यपि निर्विवादः, किन्तु क्व लिखितम् इति सन्धातुं न शक्यते। यः अपि क्वाचितकं वाक्यं न जाने क्व लिखितं, किन्तु तत्र उदाहरणम् एकं स्वरूपरूपं प्रसरस्थितिविलयभेदतस्त्रिविधम् प्रत्येकम् उदयस्थितिलयविश्रमतश्चतुर्विधं तदपि इति वसुपञ्चकसंख्यं विधाय सहजस्वरूपमात्मीयं विश्वविवर्तावर्तप्रवर्तकं जयति ते रूपम्। भगवतः वा रूपम् एकं स्वस्वरूपं स्वात्मतया अवस्था स्वमहिमनि अवस्थितम् एकं रूपं वर्तते। तत्र सद्वितीयत्वं नास्ति। स्वप्रकाशात्मना स्वसंविदाकारतया अवस्थानं तद्भवताम् एकं रूपम्। प्रसरस्थितिविलयभेदेन त्रिविधं जायते उत्पत्ति लय प्रतिरोधान। प्रत्येकम् उदयस्थितिलय विश्रमतश्चतुर्विधम्। चतुर्विधम् उदये स्थितिः इत्यस्यापि विश्रमः न भवति मन्ये, लये विश्रमः भवति। उदये विश्रमः न भवति, स्थितौ विश्रमः न भवति, लये विश्रमः भवति। अतएव उदयस्थितिलय इति विश्रमः चतुर्धः उदय विश्रमः स्थिति संबंधी लय संबंधी विश्रमः इति वसुपंचकसंख्यम्। इति वसुपंचकसंख्यम्। इस वसुपंचकं किम्? अष्टपंचकम्। वसुपंचकम् त्रयोदश संख्यम्। त्रयोदश संख्यम्। उदय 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 स्थिति उदय संहार उदय विश्रमः स्थिति उदयः स्थिति स्थितिः स्थितिलयः स्थिति विश्रामः लय लय स्थिति लय सृष्टिः लय लय उदयः लय स्थितिः लय लय लयः लय संहारः। एवं चतुर्विध वसुपंचक त्रयोदश एव भवति। त्रयोदश एव भवति। त्रयोदशानां
तत्र ये अस्मिन् वीरावली स्तोत्रे क्रमवीरावली-स्तोत्रे 13 एव श्लोकाः सन्ति। इति वसुपञ्चकसङ्ख्यं विधाय सहजस्वरूपमात्मीयं विश्वविवरतावर्तप्रवर्तकं जयति ते रूपं कीदृशं रूपं यः स्वस्वरूपं पुरा एव व्याख्यातं तद्भवति तव स्वस्वरूपम् एव जयति। अर्थात सृष्ट्यादि दशापन्नं रूपं तत्र व्यवहितं रूपं उत्कृष्टं जयः नाम उत्कर्षाविष्कारः, जय रूपम उत्कर्षस्याविष्कारः स्वस्वरूपेण अर्थात द्वादश दशातीतं भवतां यत् प्रामाथिकं स्वरूपं तस्य जयः तस्य उत्कृष्टत्वं तस्य एव उत्कृष्टत्वम्। अथ इदानीं प्रकृतेः त्रिगुणात्मकत्वेपि सत्त्वगुणस्य विहितकर्मानुष्ठानहेतोः विहितकर्मानुष्ठान संप्रापित दयोदय हेतुश्च कालिका शक्ति वपुरूपत्वं तमसश्च निषिध्यमान क्रमहेतोः तेन रूपेण निषिध्यमानत्वं रजश्च यथा यथं सदसद्रूपाभ्यां सत्त्वतमोभ्यां भिन्नरूपस्य सत्त्वतमोद्वयरूपत्वं च प्रदर्शयितु कामः सत्त्व वपुष्ट्वेन निरतिशय उदयवतीं महाकालिकां वस्तुवृत्तम् अवलम्ब्य स्तौति। विसरदशा प्रपंच अद्वैत दशायां आपन्नं रूपं बहिर्विजृंभितं रूपम्। इदानीं भगवत्याः बहिः प्रसरदशायां तत्र विजृंभा और क्षेप विसृंभा कलपदम् इति परिभाष्य तत्र त्रयोदश विधत्वम् और भगवत्याः यस्वस्वरूपं तस्यैव प्राधान्येन स्तुत्या तस्यैव स्तुति विषयत्वम् इति प्रतिपाद्य इदानीं सत्त्वतमोद्वयरूपत्वं त्रिगुणात्मकं रूपं तत्र कर्म उपासना और ज्ञान इति प्राधान्येन त्रयाणाम् एव रूपम् अत्र प्रदर्शयितु कामः सत्त्वपुष्ट्वेन सत्त्वपुष्ट्वेन निर्दिशय दयोदयवतीं महाकालिकां वस्तुवृत्तम् आलम्ब्य स्तौति। सत्त्वमम्ब विहितस्य वस्तुनः कोगतः भट्टजी जी स्वामी चरण। सत्त्वमम्ब विहितस्य वस्तुनः तत्त्वमम्ब विहितस्य वस्तुना तत्प्रसादित दयोदयं वपुः प्रसादित योदयं वपुः तत्प्रसादित दयोदयं वपुः तत्प्रसादित दयोदयं वपुः स्यात्तमश्च यदिदं निषिध्यते स्यात्तमश्च यदिदं निषिध्यते द्विरजो सदसन्यरूपतः द्विरजो सदसन्यरूपतः सद असद अन्यरूपतः सद असद अन्यरूपतः सत्त्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेय उपायनं वपुः वेदक्रिया योगतपः समाधिभिः तवार्हणं येन जनः समीहते। सत्त्वं विशुद्धं वसुदेव शब्दितं यदीयते नाम पुमानपावृतः। तेभ्यः भगवतः त्रिगुणात्मकत्वे सत्यपि भगवत्या कालगर्षिण्याः त्रिगुणात्मकत्वे सति अपि विशुद्धसत्त्वप्राधान्यम् एव रूपं प्रशस्तम् इति अस्मिन् श्लोके प्रतिपादयिष्यामः। अस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परम ओम नमः शिवाय सततम् ओम नमः शिवाय ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासिने
अच्छा जी, नारायण। प्रणाम से स्वामी जी। ओ, आचार्य चरण कमलेभ्यो नमः। नारायण प्रणाम स्वामी जी। नारायण नारायण। नमो नारायण स्वामी जी।